नमस्कार। जैसे कि हम जानते हैं, हमारे विश्व में अनेक भाषाएं बोली जाती हैं और हर एक भाषाओं की उत्पत्ति संस्कृत भाषा से हुई है। इसलिए संस्कृत भाषा को भाषाओं की जननी मानते हैं। तो ये कार्यक्रम सरस्वती प्रथमा भाग एकादश वर्गाय संस्कृतस्य पाठ्यपुस्तकम के द्वितीय पाठ ऋतु चित्रणम से ली गई है। प्रस्तुत पाठ आदिकवि महर्षि वाल्मीकि कृत रामायण के किष्किंध्या, आरण्य तथा सुंदर कांडों से संकलित है। रामायण संस्कृत साहित्य का आदि महाकाव्य माना जाता है। इस ग्रंथ का सांस्कृतिक महत्व बहुत अधिक है। इसमें महर्षि वाल्मीकि ने जीवन के आदर्शभूत और शाश्वत मूल्यों का निर्देश किया है। इसमें राजा, प्रजा, पुत्र, माता, पत्नी, पति, सेवक आदि के पारस्परिक संबंधों का एक आदर्श स्वरूप प्रस्तुत किया गया है। इस महाकाव्य में वाल्मीकि का प्रकृति चित्रण अत्यंत मनोरम एवं हृदय आकर्षक है। इस पाठ में प्रथम से लेकर तृतीय श्लोकों में वसंत ऋतु का, चतुर्थ से लेकर षष्ठम श्लोकों में वर्षा ऋतु का, सप्तम एवं अष्टम श्लोक में शरद ऋतु का, नवम में हेमंत तथा दशम में शिशिर ऋतु का और एकादश में चंद्रोदय का विशद एवं नमोहारी वर्णन किया गया है। आज देखेंगे इस कार्यक्रम का सबसे पहला भाग। इसे सरल संस्कृत में समझाने के लिए हमारे साथ उपस्थित है डॉक्टर लक्ष्मीधर पंडा। सुप्रभातं छात्रः। अद्य वयम् एकादशकक्षायाः शाश्वती इति पुस्तकस्य ऋतुचित्रणम् इति विषयं पठामः। अयं विषयः आदिकवि महर्षि वाल्मीकि कृत रामायण महाकाव्यात् सङ्कलितः। रामायणे यद्यपि सप्तकाण्डाः भवन्ति तथापि विषयोऽयं किष्किन्ध्या, आरण्यक, सुन्दराकाण्डेभ्यः समानीतः। रामायणं संस्कृतसाहित्यस्य आदिकाव्यं भवति। अस्यैव ग्रन्थस्य सांस्कृतिक, सामाजिक, आध्यात्मिक, पारिवारिकादिमहत्त्वम् आदर्शभूतं शाश्वततत्त्वं च सर्वजनविदितम्। राजा, प्रजा, माता, पिता, पति, पत्नी, पुत्र, सेवकादीनां पारस्परिकसहसम्बन्धस्य एकम् आदर्शस्वरूपम् अस्मिन् महाकाव्ये प्रस्तुतं वर्तते। न केवलं तावत् अपि च अत्र वाल्मीकिना अत्यन्तमनोरमशैल्या हृदयाकर्षकरीत्या प्रकृत्याः वर्णनं कृतं। तत्रापि ऋतुचित्रणं प्रमुखं स्थानं भजते। अतः प्रसङ्गेऽस्मिन् आदौ वयं वसन्तऋतोः विषये पठामः। अस्य पाठस्य प्रथमश्लोकत्रयं रामायणमहाकाव्यस्य किष्किन्ध्याकाण्डात् आगतमस्ति, यत्र वसन्तऋतोः विषये वर्णना वर्तते। तद्यथा सुखानिलोऽयं सौमित्रे कालः प्रचुरमन्मथः गन्धवान् सुरभिर्मासो जातपुष्पफलद्रुमः। अस्य श्लोकस्य अन्वयः यथा: हे सौमित्रे, अयं कालः प्रचुरमन्मथः सुखानिलः च, सुरभिः मासः जातपुष्पफलद्रुमः गन्धवान् च भवति। अस्य श्लोकस्य अर्थः भवति यथा: अयं कालः नाम समयः प्रचुरमन्मथः अर्थात् मनसः प्रफुल्लावस्था, मनसः कामोद्दीपक अवस्था वा। सुखानिलः च, अनिलः नाम पवनः। पवन इति पदस्य पर्यायवाचि पदानि अमरकोशे उक्तानि, यथा गन्धवाः निलासुगाः इति। पुनश्च उच्यते सुरभिः मासः जातपुष्पफलद्रुमः। सुरभिः नाम कः? सौम्यगन्धयुक्तः, मनोहरः वा। एवं रूपेण
सुरभिर्मासः अर्थात् मनोहरः मासः। कः सः मनोहरः मासः? अर्थात् वसन्तमासः, वसन्तकालः वा। अत्र प्रश्नः भवति, वसन्तकालः कीदृशः भवति? जातपुष्पफलद्रुमः गन्धवान् च अयं कालः सुगन्धयुक्तः भवति। द्रुमः नाम वृक्षः, महीरुहः, द्रुमागमः इति अमरकोशे। जातपुष्पफलद्रुमः अर्थात् वृक्षेषु पुष्पाणि फलानि च जायन्ते। वृक्षः फलपुष्पैः सुशोभितः भवति। वृक्षः फलपुष्पैः सुशोभितः सन् किं भवति? वृक्षः फलपुष्पैः सुशोभितः सन् गन्धवान् भवति, सुगन्धं वितरति वा। अतः वनवासकाले रामलक्ष्मणौ यदा किष्किन्धापर्वते आस्तां तदानीं रामचन्द्रः सुमित्रानन्दनं लक्ष्मणं सौमित्रे इति सम्बोधनपूर्वकं वसन्तकालः कथं मधुमयः भवति इति वर्णयति। छात्रः, लक्ष्मणस्य नाम सौमित्री इति कथं जानन्ति वा भवन्तः? नहि? ओहो, तर्हि शृण्वन्तु। लक्ष्मणस्य मातुः नाम सुमित्रा। सुमित्रायाः पुत्रत्वात् लक्ष्मणस्य अपरं नाम सौमित्री इति। अतः ज्येष्ठभ्राता रामचन्द्रः लक्ष्मणं हे सौमित्रे इति सम्बोधयति। कविः महर्षि वाल्मीकिः रामचन्द्रस्य कण्ठे वसन्तकालस्य वर्णनां कृत्वा कथयति, अस्मिन् वसन्तकाले वृक्षः फलपुष्पैः सुशोभिताः सन्तः सुगन्धं वितरन्ति। पवनः मन्दं वहति, तस्मात् मृदुमन्दपवनस्य संस्पर्शेण जनाः सुखम् अनुभवन्ति। मनः प्रफुल्लितः च भवति, यतः सुशीतलपवनः वहति, वृक्षाः सुगन्धं वितरन्ति च। तस्मात् मनसि अवश्यं कामोद्दीपकभावनाः सञ्जायन्ते इति अस्य श्लोकस्य अर्थः। सम्प्रति श्लोके विद्यमान व्याकरणांशान् पश्यामः छात्राः। यथा सुखानिलोयम् इति पदस्य सन्धिविच्छेदः भवति सुख युक्त अनिलः, सुखानिलः इति दीर्घसन्धिः। सुखानिलोयम्, सुखानिलः युक्त अयम् इति पूर्वरूपसन्धिः। पुनश्च सौमित्रे इति सौमित्री शब्दस्य सम्बोधन एकवचनरूपम्। कालः अर्थात् समयः। मन्मथः नाम मनसि प्रफुल्लतायाः सञ्चारः। गन्धवान्, गन्धः अस्य अस्ति इति तदस्यास्त्यस्मिन्निति मतुप्रत्ययः। सुरभिर्मासो, सुरभिः मासः इति विसर्गसन्धिः। जात इति शब्दस्य जन् धातोः क्तप्रत्यये रूपं भवति। ज्ञातं छात्रः? तर्हि सम्प्रति द्वितीयश्लोकं पठामः। यथा पुष्पभारसमृद्धानि शिखराणि समन्ततः लताभिः पुष्पिताग्राभिः रूपगूढानि सर्वतः। पुनश्च एकवारं श्लोकम् उच्चारयामि। पुष्पभारसमृद्धानि शिखराणि समन्ततः लताभिः पुष्पिताग्राभिः रूपगूढानि सर्वतः। अस्य श्लोकस्य अन्वयं जानीमः। शिखराणि समन्ततः पुष्पभारसमृद्धानि भवन्ति, पुष्पिताग्राभिः लताभिः सर्वतः उपगूढानि भवन्ति। छात्रः, अस्य श्लोकस्य अर्थं ज्ञातुम् अहं प्रश्न उत्तरपूर्वकं भवतां कृते वच्मि। शिखराणि कथं भवन्ति? शिखराणि पुष्पभारसमृद्धानि भवन्ति। शिखराणि कुत्र पुष्पभारसमृद्धानि भवन्ति? शिखराणि समन्ततः पुष्पभारसमृद्धानि भवन्ति इति।
शिखरं नाम अग्रभागः इति। कस्य अग्रभागः नाम पुष्पभारैः। कस्य अग्रभागः पुष्पभारैः समृद्धः भवति नाम वृक्षस्य अग्रभागः इति। अर्थात् अत्र शिखराणि नाम वृक्षाग्रभागः इति। पुष्पभार समृद्धानि पुष्पभारैः समृद्धानि इति। अर्थात् वसन्तकाले वृक्षेषु पुष्पाणि विकसन्ति, तस्मात् पुष्पाणां भारैः सुसमृद्धः भवति वृक्षस्य अग्रभागः। समन्ततः नाम चतुर्दिगः। वसन्तकाले न केवलम् एकस्मिन् स्थाने न वा एकस्मिन् वृक्षे पुष्पाणि विकसन्ति, अपि च चतुर्षु दिक्षु विद्यमानेषु सर्वेषु वृक्षेषु पुष्पाणि विकसन्ति। पुनः वसन्तकाले किं भवति नाम पुष्पिताग्राभिः लताभिः सर्वतः उपगूढानि भवन्ति। पुष्पिताग्राभिः पुष्पितम् अग्रभागः, ताभिः पुष्पिताग्राभिः लताभिः इति। अर्थात् लतानाम् अग्रभागः पुष्पैः सर्वतः नाम सर्वस्मिन् स्थाने, उपगूढानि नाम प्रपूरितानि। अर्थात् वसन्त ऋतौ सर्वस्मिन् स्थाने लतासु पुष्पाणि प्रपूरितानि सुशोभितानि च भवन्ति इति। एवं रूपेण वसन्तकाले वृक्षाणाम् अग्रभागः पुष्पभारैः सुसमृद्धः, पुष्पैः प्रपूरिताः लताः च प्रत्येकस्मिन् स्थाने सुशोभिताः भवन्ति इति। सम्प्रति अत्र श्लोके विद्यमान व्याकरणांशान् जानीमः। शिखराणि। शिखर इति अकारान्त नपुंसकलिङ्ग शब्दस्य प्रथमा विभक्तौ बहुवचन रूपम्। समन्ततः नाम चतुर्दिगः सर्वस्मिन् स्थाने वा। पुष्पभार समृद्धानि पुष्पभारैः समृद्धानि इति तृतीया तत्पुरुष समासः। पुष्पित पुष्पशब्दात् इतच् प्रत्ययः। पुष्पिताग्राभिः पुष्पित युक्त अग्राभिः इति दीर्घसन्धिः। गूढः गुह् धातोः क्तप् प्रत्ययः। उपगूढानि इत्यत्र उप इति उपसर्गः। सर्वतः इति अव्ययपदं च। अवगच्छन्ति छात्राः? ओहो शोभनं। तर्हि छात्राः इदानीं वयम् अस्य पाठस्य तृतीयश्लोकं पठामः। यथा पतितैः पतमानैश्च पादपस्थैश्च मारुतः कुसुमैः पश्य सौमित्रे क्रीडन्नेव समन्ततः इति। अस्य श्लोकस्य अन्वयं जानीमः। सौमित्रे पश्य मारुतः पतितैः पतमानैः पादपस्थैः च कुसुमैः समन्ततः क्रीडन्निव दृश्यते इति। अस्य श्लोकस्य अर्थं विचारयामः। किष्किन्ध्या पर्वते रामलक्ष्मणयोः अवस्थानसमये वसन्त ऋतोः आगमनं भवति। तत्र मृदुमन्दसमीरणः मनसि प्रफुल्लतां जनयति। जनाः कामभावनायां निमज्जिताः भवन्ति। वृक्षेषु फलपुष्पाणि विकसितानि जायन्ते। सर्वत्र सुगन्धयुक्तः परिवेशः भवति। अपि च चतुर्षु दिक्षु वृक्षलताः पुष्पभारैः सुसमृद्धाः भूत्वा पृथिव्याः शोभां वर्धयन्ति इति आद्यश्लोकद्वयोः वर्णना वर्तते। अत्रापि श्लोके रामचन्द्रः अनुजं लक्ष्मणं सौमित्रे इति सम्बोध्य त्वं पश्य इति वदति। किं पश्यति लक्ष्मणः नाम कथं मारुतः पतितैः पतमानैः पादपस्थैः च कुसुमैः सर्वत्र क्रीडन्निव दृश्यते तद्द्रष्टुं रामचन्द्रः लक्ष्मणं वदति। मारुतः नाम पवनः। पवनः किं करोति? पतितैः कुसुमैः पतमानैः कुसुमैः पादपस्थैः कुसुमैः च क्रीडन्निव भाति। कुसुमः नाम
पुष्पम तैहि कुसुमैहि नाम पुष्पैहि कीदृशैहि पुष्पैहि नाम पतितैहि पुष्पैहि अर्थात यानि पुष्पाणि वृक्षस्य अधः भूमौ वा गलितानि तादृशैः पुष्पैः पतमानैः कुसुमैः यानि पुष्पाणि वृक्षच्युतानि न तु भूलुण्ठितानि अर्थात वृक्षात् पतन्ति सन्ति तादृशैः पुष्पैः पादपस्थैः कुसुमैः पादपः नाम वृक्षः पादपे तिष्ठन्ति इति पादपस्थः तैः पादपस्थैः अर्थात यानि पुष्पाणि वृक्षे शोभमानानि सन्ति तादृशैः पुष्पैः समन्ततः क्रीडन्निव भवति समन्ततः नाम चतुर्पार्श्वे चतुर्दिगे वा क्रीडन्निव नाम क्रीडां रचयन् इव भाति नाम शोभते दृश्यते वा अर्थात हे वीर लक्ष्मण त्वं पश्य पवनः कथम् अस्मिन् वसन्तकाले भूमौ पतितैः पुष्पैः वृक्षच्युतैः पुष्पैः वृक्षे विराजमानैः शोभमानैः वा पुष्पैः क्रीडति खेलति इति अवगच्छन्ति छात्रः सम्प्रति श्लोकेऽस्मिन् विद्यमान व्याकरणांशान् विचारयामः पतितैः पत् धातोः तप् प्रत्यये पतित पुनः तस्मात् तृतीया बहुवचने पतितैः इति रूपम् पतमानैः पत् धातोः सानच् प्रत्यये पतमान इति रूपम् पुनः तस्मात् तृतीया बहुवचने पतमानैः इति रूपम् पादपस्थैः पादपे तिष्ठन्ति इति पादपस्थः इति विग्रहे तस्मात् पुनः तृतीया बहुवचनरूपं पादपस्थैः इति पादपस्थैश्च पादपस्थैः युक्त च इति विसर्गसन्धिः कुसुमैः कुसुम इति अकारान्त नपुंसकलिङ्गशब्दस्य तृतीया बहुवचने कुसुमैः इति रूपं भवति अत्र कुसुमैः इति विशेष्य पदं पतितैः पतमानैः पादपस्थैः इत्येतानि तस्य विशेषणपदानि समन्ततः इत्यस्यार्थः भवति सर्वतः चतुःपार्श्वे चतुर्दिगे वा क्रीडन्निव क्रीडन् युक्त इव पश्य दृष्धातोः लोट्लकारस्य मध्यमपुरुषैकवचने पश्य इति रूपम् इव नाम सदृशः च इव इति अत्र अव्ययपदद्वयम् छात्राः भवन्तः उपर्युक्तश्लोकत्रयं स्मरन्तु अग्रिमकालांशे वर्षा ऋतोः सन्दर्भे पठिष्यामः धन्यवादाः छात्राः पुनर्मिलामः। ये था ऋतु चित्रणम का पहला भाग। अगले अध्याय में इस कार्यक्रम का हम देखेंगे दूसरा भाग। तब तक के लिए आज्ञा दीजिए। नमस्कार।